उत्पश्यामि द्रुतमपि सखे मत्प्रियार्थं जियासोः कालक्षेपं ककुभसुरभौ पर्वते पर्वते ते शुक्लापाङ्गैः सजलनयनैः स्वागतीकृत्य केकाः प्रत्युद्यातः कथमपि भवान् गन्तुमासु व्यवस्येत् उत्पश्यामि द्रुतम् अपि सखे मत्प्रियार्थं ययासोः कालक्षेपं ककुभसुरभौ पर्वते पर्वते ते शुक्लापाङ्गैः सजलनयनैः स्वागतीकृत्य केकाः प्रत्युद्यातः कथमपि भवान् गन्तुमासु व्यवस्येत् उत्पश्यामि इति क्रियापदं व्यवस्येत् इति वाक्यद्वयमस्ति। हे सखे मेघ जलद हे सखे मम सखे अहम् उत्पश्यामि अहम् एवं संभावयामि उत्प्रेक्षे संभावयामि I anticipate किम् anticipate किम् उत्पश्यामि कालक्षेपम् उत्पश्यामि कालक्षेपं नाम कालस्य विलम्बम् उत्पश्यामि क्षेपः नाम विलम्ब क्षेपः नाम निन्दा क्षेपः नाम निन्दाप्यस्ति क्षेपः अधिक्षेपः नाम निन्दा निन्दा और accusation also आरोपः इत्यपि क्षेपः निन्दा इत्यस्ति क्षेपः नाम विलम्बः इत्यपि अस्ति विलम्बः पोस्ट्पोन्मेंट व्याक्षेपः इति वदामः व्याक्षेपन्तु विलम्बं कुर्वन्तु इति वदामः कस्य प्रोक्रास्टिनेशन् पोस्ट्पोन्मेंट यासोः तव यासोः गन्तुमिच्छोः यातुमिच्छोः यासुः सन्नन्तप्रयोगः सन्नन्त इच्छार्थे सन्नन्तः सन्नन्तप्रयोगः यासोः गन्तुमिच्छोः हे सखे मत्प्रियार्थं मम भार्यार्थं सन्देशं कृत्वा गन्तुम् इच्छोः ते तव कालक्षेपम् उत्पश्यामि द्रुतमपि यद्यपि वेगं गन्तुम् इच्छोः द्रुतं यासोः अपि ते द्रुतं हे सखे मत्प्रियार्थं द्रुतं यासोः अपि ते पर्वते पर्वते ककुभसुरभौ कालक्षेपम् उत्पश्यामि ककुभ पुष्पाणां सुरभिः सुगन्धः पर्वतेषु यथा वर्षारम्भे ककुभ पुष्पाणि विकसन्ति पुष्पाणां तेषां सुरभिविशेषेण सम्पूरितानि वर्तन्ते पर्वताः इति कृत्वा प्रतिपर्वतं किञ्चित् आघ्राय सुगन्धमाघ्राय किञ्चित् स्थित्वा स्थगित्वा स्थागं मेघः अग्रे गच्छति किञ्चित् कालक्षेपं भवति किञ्चित् विलम्बः भवति भवति इति न भवेदिति उत्पश्यामि संभावयामि मत्प्रियार्थं द्रुतमपि हे सखे द्रुतं यासोः अपि पर्वते पर्वते कुकुभसुरभौ ते कालक्षेपम् उत्पश्यामि अन्यकारणमपि अस्ति विलम्बस्य अन्यकारणमपि अस्ति तदत्र उच्यते शुक्लापाङ्गैः मयूरैः शुक्लापाङ्गः मयूरः शुक्लापाङ्गैः मयूरैः कीदृशैः मयूरैः सजलनयनैः आनन्दबाष्पपूर्णनयनैः नेत्रैः मेघस्य आगमेन हृष्टाः हृष्टपुष्टाः मयूराः सजलनयनाः भवन्ति आनन्दबाष्पपूर्णनेत्राः भवन्ति मयूराः इति कृत्वा ते स्वागतं कुर्वन्ति मेघस्य स्वागतं कथं कुर्वन्ति स्वकीयकेकाभिः केकाः मयूरवाणी मयूरध्वनि केका इति मयूरध्वनिः केकाः तत्र सर्वे अपि मयूराः केकां कुर्वन्ति इति कृत्वा केकाः इति बहुवचनं केकाः अत्र केकाः द्वितीया बहुवचनान्त केकाः स्वागतीकृत्य केकामाध्यमेन एव मेघस्य स्वागतं कुर्वन्ति एते मयूराः
सजल नयनैः स आनंद बाष्प नेत्रैः मयूरैः केकाः स्वागतीकृत्य प्रत्युद्यातः त्वमसि प्रत्युद्यानं प्रत्युद्गमनं प्रत्युद्गमः इति पूर्वमेव रघुवंशे दृष्टवन्तः यथा अहिताग्नयः कुटीरप्रवेशं कुर्वन्ति तत्र सुप्ताग्नयः अपि उत्थाय प्रत्युद्गमनं कुर्वन्ति सज्ज्वालाः अग्नयः तत्र उज्ज्वलिताः भवन्ति उज्ज्वलिताः अहिताग्नि उन्मुखाः भवन्ति तस्य एव प्रत्युद्गमनं प्रत्युद्यानम् इति वदामः टेक्निकल् टर्म् अस्ति श्रौतविधिप्रकारम् अहिताग्नयः ये सन्ति अग्निहोत्रादि अग्निकर्म श्रौतकर्म कुर्वन्ति तेषाम् अग्निः पुत्रवद् भवन्ति अग्नयः अग्नित्रयमस्ति किल तारपत्याग्निः आहवनीयाग्निः दक्षिणाग्निः ते अग्नित्रयमस्ति पुत्रवद् भान्ति ते सर्वे पुत्रवद् भान्ति प्रोषितः आहिताग्निः प्रत्यागच्छति तस्य प्रत्यागमने अग्नयः उज्ज्वलिताः भवन्ति इति कृत्वा प्रत्युद्या तादृशमेव शुक्ला मयूरैः प्रत्युद्यातः भवति मेघः यथैव मेघः आगच्छति हृष्टाः मयूराः नृत्यन्ति इति कृत्वा केकाः स्वागतीकृत्य शुक्लापाङ्गैः सजलनयनैः शुक्लापाङ्गैः प्रत्युद्यातः भवान् हे मेघ भवान् कथमपि आशु गन्तुं व्यवस्येत् ततः शीघ्रं प्रस्थातुं व्यवस्येत् यत्नं कुरु इत्यर्थः यतस्व व्यवस्येत् यतस्व इत्यर्थः हे सखे मेघ मत्प्रियार्थं यथा तथा द्रुतं क्षिप्रं लघु क्षिप्रम् अरं द्रुतम् अरं नाम द्रुतम् अरं क्षिप्रं लघु अरं द्रुतम् इत्यमरः इयासोः यातुमिच्छोः अपि यातेः सन्नन्ताद् उप्रत्ययः उ इति यासुः इयासोः सन्नन्तप्रत्ययः सकारः या स यिया स तत्र द्वित्वं यातेः सन्नन्ताद् उप्रत्ययः ते तव ककुभैः कुटज कुसुमैः सुरभौ सुगन्धिनी ककुभः कुटजे अर्जुने इति शब्दार्णवे पर्वते पर्वते प्रतिपर्वतं वीप्सायां दुरुक्तिः कालक्षेपं कालविलम्बं क्षेपो विलम्बे निन्दायाम् इति विश्वः उत्पश्यामि उत्प्रेक्षे विलम्ब हेतुं दर्शयन् आशुगमनं प्रार्थयते शुक्लेति सजलानि सानन्दबाष्पानि नयनानि येषान्तैः शुक्लापाङ्गैः मयूरैः मयूरो बर्हिणो बर्हि शुक्लापाङ्गशिखाबलः इति यादवः केकाः स्ववाणीः केकावाणी मयूरस्य त्यमरः स्वागतीकृत्य स्वागतवचनीकृत्य प्रत्युद्यातः प्रत्युद्गतः मयूरवाणीकृत आतिथ्यः इत्यर्थः भवान् कथमपि यथाकथञ्चित् आशु गन्तुं व्यवस्येत् उद्युञ्जीत उद्युक्तो भव प्रार्थने लिङ् शेषे प्रथमः इति प्रथमपुरुषः भवान् इत्यस्ति किल तत्र शेषश्चायं भवच्छब्दः युष्मदस्मत् शब्दव्यतिरेकात् शेषे प्रथमः इति सूत्रं केकाः इत्यत्र केकासु आरोप्यमाणस्य स्वागतवचनस्य प्रकृतप्रत्युद्गमन उपयोगात् परिणामालङ्कारः तदुक्तम् अलङ्कारसर्वस्वे आरोप्यमाणस्य प्रकृतोपयोगित्वे परिणामः इत्यर्थः अत्र अर्थः कः इत्युक्ते आरोप्यमाणस्य प्रकृत उपयोगित्वे तत्र केका ध्वनिः अस्ति किल तस्मिन्नेव स्वागतवचनम् आरोपितं स्वागतवचनेन प्रत्युद्गच्छन्ति स्वागतवचनेन एव प्रत्युद्गच्छन्ति मयूराः इति कृत्वा परिणामालङ्कारः तस्य उपयोगित्वं किम् उपयोगित्वं तु प्रत्युद्गमनम् इत्यर्थः अस्तु पुनः एकवारं पठामः उत्पश्यामि धृतमपि सखे मत्प्रियार्थं यासोः कालक्षेपं ककुभसुरभौ पर्वते पर्वते ते शुक्लापाङ्गैः सजलनयनैः स्वागतीकृत्य केकाः प्रत्युद्यातः कथमपि भवान् गन्तुमाशु व्यवस्थे